ब्रह्मदत्तः पाञ्चालराजः ब्रह्मदत्तः बहु करुणावान् आसीत्। सः धर्मेण राज्यपरिपालनं करोति स्म। सर्वेषां प्राणिनां भाषाः ज्ञातुं तस्मिन् विशिष्टा शक्तिः आसीत्। एकदा सः सायंकाले पत्न्या सह उद्याने विहरन् आसीत्। तदा सः समीपे विद्यमानं गुल्मं दृष्ट्वा उच्चैः हसितवान्। राज्ञी अपि गुल्मं दृष्टवती। तत्र किमपि न आसीत्। अतः सा पतिं पृष्टवती, प्रभो, भवतः हासस्य कारणं किम् इति। विशिष्टं कारणं किमपि नास्ति, त्यजतु तत् इति उक्तवान् राजा। एतेन उत्तरेण राज्ञी न तृप्ता। परिसरः प्रशान्तः निश्शब्दः च अस्ति। तथापि भवान् किमर्थं हसितवान्? हासकारणं भवता वक्तव्यम् एव इति अनुरोधपूर्वकम् उक्तवती राज्ञी। ब्रह्मदत्तः सत्यसन्धः राजा इति कारणतः सर्वेषां प्राणिनां भाषाः ज्ञातुं शक्नोति स्म। गुल्मे द्वे पिपीलिके अल्पविषयार्थं महान्तं कलहं कुर्वत्यौ आस्ताम्। तद्दृष्टवतः मम हासः आगतः इति उक्तवान् ब्रह्मदत्तः। परन्तु राज्ञी तस्मिन् न विश्वसितवती। राजा परिहासार्थं किमपि वदन् अस्ति इति मत्वा सा उक्तवती, भवान् यत् वदते तस्मिन् विश्वसितुम् अहं मन्दमतिः न इति। मया उक्तम् अक्षरशः सत्यम् इति राजा पुनः उक्तवान्। तदा राज्ञी पृष्टवती, तर्हि एतादृशी अपूर्वा शक्तिः कुतः प्राप्ता भवता इति। स्वेन तादृशी शक्तिः कथं प्राप्ता इति न जानाति स्म। अतः सः तस्मिन् विषये गभीरं चिन्तनम् आरब्धवान्। ध्यानमग्नः सन् सः देवं प्रार्थितवान्। अनन्तरदिने राजभवनस्य समीपे यदा सः आसीत्, तदा अटन् कश्चित् वृद्धः ब्राह्मणः तं दृष्ट्वा एकं श्लोकम् उक्तवान्। तस्मिन् श्लोके ब्रह्मदत्तस्य पूर्वजन्मनः कथा वर्णिता आसीत्। ब्रह्मदत्तः पूर्वः कश्चित् मुनिकुमारः आसीत्। कदाचित् सर्वत्र क्षामः आगतः। अथ कदाचित् बुभुक्षां सोढुम् अशक्तवान् सः गुरोः एकं पशुं मारयित्वा तस्य मांसं खादितवान् आसीत्। एतस्य पापस्य फलेन सः बहूनि जन्मनि प्राप्य कष्टानि अनुभूतवान् आसीत्। पुनः मुनिकुमाररूपेण जन्म प्राप्तवान् आसीत् तेन। तदा सः एकस्य राज्ञः वैभवं दृष्ट्वा आश्चर्यचकितः। तेन अस्मिन् जन्मनि सः राज्ञः जन्म प्राप्तवान् आसीत्। सर्वेषु प्राणिषु आत्मानं द्रष्टुं सः पूर्वजन्मनि समर्थः आसीत् इति कारणतः राजजन्मनि अपि प्राणिनां भाषाः ज्ञातुं शक्तः आसीत् सः। पूर्वजन्मनः स्मरणेन राजा मूर्छितः अभवत्। किञ्चित् कालानन्तरं जागरितः सः राजा भक्तिमार्गेण एव गच्छन् शेषजीवनं यापितवान्। पूर्वजन्मनि सम्पादिता शक्तिः अपरस्मिन् जन्मनि प्रकटिता भवति इति ब्रह्मदत्तस्य एषा कथा अस्मान् बोधयति।